समुपस्थितेभ्यः विद्वज्जनेभ्यो नमो नमः। संस्कृत साहित्ये शोधस्य नवीनाः संभावनाः इति विषयमधिकृत्य अहं किञ्चित् संस्कृत साहित्यस्य विकासयात्रा परशताब्दीषु विस्तारिता प्रसृता वा वर्तते। प्रायशः 10,000 कालः 12,000 वा कालः संस्कृत साहित्यस्य विकासावधित्वेन अस्माभिः निर्णेतुं शक्यते। तत्र पंचसु अवस्थासु वा संस्कृत साहित्यस्य विकासयात्रा प्रावर्तत इति मम विचारः वर्तते। प्रथमः कालः उद्भवकालः मन्त्रकालो वा अयं कालः विक्रमादित्यात् ईसातो वा 10,000 वर्षाणि प्राक् प्रारभत। ईसातः विक्रमादित्यतः 10,000 वर्षाणि पूर्वम् आरब्धः अयं कालः विक्रमपूर्वात् ईसापूर्वात् वा 7म शताब्दी पर्यन्तं प्रचलति इति प्रायशः 11,000 वर्षेषु 12,000 वर्षेषु अयं प्रस्तुतः कालः वैदिककालो वा मन्त्रकालो वा वर्तते। अत्र बहवः ग्रन्थाः संहिताः ब्राह्मणग्रन्थाः उपनिषदः आरण्यकग्रन्थाः सूत्रग्रन्थाः एते वैदिकसाहित्यग्रन्थाः अत्र प्रणीताः। एतेषु ग्रन्थेषु केचन तादृशाः ग्रन्थाः सन्ति ये नवाविष्कृताः सन्ति, पूर्वं नैव अज्ञायन्त। यथा पाधूलसूत्रम् इति ब्रजबिहारी चौबे महोदयेन नवीनः ग्रन्थः आविष्कृत्य प्रकाशितः। स ग्रन्थः यदि नैव शोधकार्याय गृहीतः तर्हि तद्विषये कार्यं कर्तुं शक्यते इति अन्वेषणं करणीयम्। अनन्तरं च ऋग्वेदस्य नवीनं संस्करणं महर्षि सांदीपनि विश्वविद्यालयात् प्रकाशितं। तत्र प्रायशः 500 मन्त्राः अधिकं सन्ति। अधिकं ये मन्त्राः सन्ति तेषां तौलनिकम् अध्ययनं करणीयं। ऋग्वेदेपि अतिरिक्तः पाठः वर्तते। तत्र कस्याञ्चित् शाखायां न्यूनाः मन्त्राः सन्ति, अन्यस्यां शाखायाम् अतिरिक्ताः मन्त्राः सन्ति इति ऋग्वेदस्य नाना संस्करणानि परामृश्य नवीनतमं यत् संस्करणं वर्तते तस्य अध्ययनं कृत्वा अतिरिक्ताः ये मन्त्राः सन्ति तेषाम् अध्ययनं तुलनात्मकम् अध्ययनं कर्तुं शक्यते इति उद्भवकालः मन्त्रकालः यः वर्तते तत्र कार्यं किञ्चित् नवीनम् अवशिष्यते। अनन्तरं च सूत्रकालः उन्मेषकालो वा आयाति। अयं कालः ईसातः विक्रमादित्यात् वा 700 वर्षाणि प्राक् आरभ्यते। ईसातः विक्रमादित्यात् वा परं तृतीयशतकं यावत् प्रचलति अयं कालः। अत्र सूत्रग्रन्थानां प्रणयनं जातं। तत्र षड्दर्शनसूत्रग्रन्थाः अत्र प्रणीताः। तथैव पाणिनेः अष्टाध्यायी महान् ग्रन्थः व्याकरणस्य अस्मिन् काले प्रणीतः। पतञ्जलेर्महाभाष्यम् अस्मिन् काले, कात्यायनस्य तत्र वार्तिकानां वा प्रणयनम् अस्मिन् काले सञ्जातम्। अतएव नाना दर्शनशाखाः नाना शास्त्रशाखाः अस्मिन् अवधौ प्रादुर्भूताः इति विकासयात्रा अग्रे प्रचलति। अत्र नवीनाः ग्रन्थाः पुनः अन्वेष्टव्याः, यतोहि नटसूत्रम् इदानीं यावत् नैव उपलभ्यते। भरतमुनेः नाट्यशास्त्रात् प्राक् नटसूत्रं वैदिकः ग्रन्थः नाट्यशास्त्रविषयकः लिखितः आसीत्। तस्य विषये अन्वेषणं करणीयं। तथैव सुबन्धोः नाट्यशास्त्रम्, अस्यापि अभिनवगुप्तेन उल्लेखः विहितः, किन्तु अयं ग्रन्थः नैव उपलभ्यते। किन्तु अस्य विषये उद्धरणानि प्राप्यन्ते, किञ्चित् अभिनवभारत्यां वा सूचना प्रदीयते। अतएव अस्य अन्वेषणं पुनः कर्तुं शक्यते। अस्य विषये सुबन्धु विषयेपि अन्वेषणं करणीयं, यतोहि सुबन्धुः ऐतिहासिकः पुरुषः वर्तते। बिन्दुसारस्य अमात्यः अयम् आसीत्। अनेन वासवदत्ता नाट्यपारा इति नाटकमपि विरचितम्।
तस्य वासवदत्ता नाट्यपाराख्यस्य नाटकस्य विवरणं किञ्चित् किञ्चित् अभिनवगुप्तेन प्रदत्तं। तेन अद्भुतं किमपि नाटकम् इदम् आसीत् सुबन्धु प्रणीतं। सुबन्धो कालः ईसातः चतुर्थ तृतीय चतुर्थ ईसा पूर्व शतकम् इति सुबन्धो कालः वर्तते। बिन्दुसारस्य अमात्यः अयम् आसीत्। अतएव महान् ग्रन्थः अस्य यः इदानीं विलुप्तप्रायः वर्तते तस्य पुनरुद्धारः कथं कर्तुं शक्यते इति विचारः करणीयः। तस्य उदाहरणानि प्राप्यन्ते, तद्विषये अन्याः सूचनाः प्राप्यन्ते वा? सुबन्धो नाटकं यत् तेन विरचितमासीत् तस्य उदाहरणानि किञ्चित् प्राप्यन्ते वा, अथवा तद्विषये सूचनाः अस्माभिः उपलभ्यन्ते इति तेषाम् अनुसन्धानं कर्तुं शक्यते। ये पाण्डुलिपिसङ्ग्रहालयाः सन्ति, ग्रन्थागाराः सन्ति, तेषु पाण्डुग्रन्थेषु यदि क्वचित् एतादृशाः ग्रन्थाः क्वचित् विलुप्तप्रायाः ग्रन्थाः पुनः यदि अनुसन्धानेन उपलभ्येरन् तर्हि तेषाम् अनुसन्धानं करणीयम्। अनन्तरं च विकासकालः भाष्यकालो वा आयाति चतुर्थशतकादारभ्य दशमशतकं यावत्। अत्र तु ग्रन्थानां महान् विस्तारः सञ्जातः, भाष्याणामपि विस्तारः सञ्जातः। टीकाग्रन्थाः अत्र अस्मिन् काले बहवः विरचिताः। ये टीकाकाराः सन्ति ते अत्यन्तमेव विलक्षणाः सन्ति, मौलिकप्रतिभासम्पन्नाः सन्ति। तेषां टीकासु मौलिकं चिन्तनं, नवीनाः विचाराः, नवीनं स्फुरणं दृश्यते। यथा वल्लभदेवः, मेघदूते वल्लभदेवस्य टीका, कुमारसम्भवे वल्लभदेवस्य टीका, तत्र उद्भावना कृता टीकाकारैः। अतएव टीकाकारः केवलं अर्थं नैव विवृणोति। केचन टीकाकाराः छात्राणाम् उपकाराय टीकां कुर्वन्ति। मल्लिनाथोऽपि तत्र सञ्जीवनी टीकां करोति, किन्तु अरुणगिरिनाथः, दक्षिणावर्तनाथः, वल्लभदेवः, एते ये टीकाकाराः सन्ति, कालिदासस्य ये टीकाकाराः सन्ति, ते काव्यशास्त्राणां महान्तः अध्येतारः सन्ति। तेषां ज्ञानं यद् वर्तते, चिन्तनमपि यद् वर्तते, तत्र नवीनं स्फुरणम् अस्माभिः अवलोक्यते। अतएव कालिदासस्य टीकाः वा सन्तु अथवा ब्रह्मसूत्रस्य भाष्याणां वा तुलनात्मकम् अध्ययनं भवेत्। बहूनि भाष्याणि ब्रह्मसूत्रस्य इदानीमपि तथा न अधीतानि। परवर्तिकालेपि ब्रह्मसूत्रस्य भाष्याणि प्रणीतानि। विश्वनाथदेवस्य रीवानरेशस्य भाष्यं वर्तते, परस्तात् प्रकाशितं। स्वामिनारायणसम्प्रदायेपि ब्रह्मसूत्रभाष्यं प्रणीतं। नवीनानि भाष्याणि यानि एतेषां सूत्रग्रन्थानां परस्तात् विरचितानि, तेषामपि अध्ययनं यदि अध्ययनं नैव कृतं तर्हि अन्वेषणं कृत्वा तेषाम् अध्ययनं कर्तुं शक्यते इति नवीनादि भवितुमर्हति। अनन्तरं विस्तारकालः चतुर्थं यत् चरणं संस्कृतसाहित्यविकासयात्रायाः समायाति। एकादशशतकादारभ्य अष्टादशशतकं यावत् अयं कालः विस्तारितः वर्तते। तत्र बहवः ग्रन्थाः नवीनाः सन्ति। तत्र सर्वथा नवीनाः विधाः प्रादुर्भूताः संस्कृतसाहित्ये। तद्विषये अहं विशिष्य वदिष्यामि। अनन्तरं च अन्तिमाया दशा, अन्तिमं यत् चरणं संस्कृतसाहित्यविकासयात्रायाः आयाति पुनरुन्मेषकालः। अष्टादशशतकादनन्तरम् अद्य यावत् अयं कालः प्रचलति इति। पञ्चसु चरणेषु, पञ्चसु अवस्थासु वा संस्कृतसाहित्यस्य या विकासयात्रा प्रचलिता वर्तते, तत्र बहवः ग्रन्थाः अस्माभिः नवीनाः अज्ञातप्रायाः ज्ञातुं शक्यन्ते। तेषाम् अध्ययनम् अस्माभिः कर्तुं शक्यते। विशिष्य केचन नवीनाः विषयाः अत्र प्रादुर्भवन्ति। यथा संस्कृतभाषाया अन्याभ्यो भाषाभ्यः सम्बन्धः, आदानं प्रदानं च। संस्कृतभाषायाः अन्याभ्यः भाषाभ्यः सह सम्पर्कः, आदानप्रदानं च इति विषयः भवितुमर्हति। अत्र बहवः पक्षाः भवितुमर्हन्ति। तमिळ्भाषया वा स्यात्, कन्नडभाषया वा स्यात्, अन्याः या भाषाः सन्ति। वैदिककाले भाषाः नाना भाषाः आसन्। जनं बिभ्रति बहुधा विवाचसं, नानाधर्माणं पृथ्वी यथौकसम् इति अथर्ववेदे पृथ्वीसूक्ते लिखितं। जनं बिभ्रति बहुधा विवाचसम्, नाना भाषणशीलाः जनाः अस्यां धरित्र्यां निवसन्ति इति विवाचसाः जनाः अत्र सन्ति इति ऋषि कथयति। अतः वैदिककाले नाना भाषाः सन्ति, केवलं संस्कृतमेव, वैदिकसंस्कृतमेव भाषा वर्तते इति तु न। नाना भाषाः सन्ति इति ऋषयः स्वयमेव कथयन्ति। आधुनिकाः ये भाषाशास्त्रिणः सन्ति तेपि कथयन्ति यत्
अयं देशः अस्माकं भारतवर्षः सदैव मल्टीलिंग्वल देशः वर्तते आसीत्। अत्यन्तं प्राचीनकालात् अनादिकालादेव अयं देशः बहुभाषी देशः वर्तते। अतएव नाना भाषाः अस्मिन् देशे पूर्वमपि प्रचलिताः आसन्, इदानीमपि प्रचलिताः सन्ति। वेदिकाः ऋषयः अपि कथयन्ति यत् नाना भाषा भाषणशीलाः जनाः अस्यां धरित्र्यां निवसन्ति। अतएव संस्कृतस्य एताभिः भाषाभिः सम्पर्कः सञ्जातः। संस्कृतेन एतासां भाषाणां क्वचित् क्वचित् शब्दावली गृहीता। एताश्च भाषाः संस्कृतेनापि अनुप्राणिताः उपजीविताः वा इति अयम् आदानप्रदानं वैदिककाले अन्याभ्यो भाषाभ्यः संस्कृतस्य यः सञ्जातः तद्विषये गहनम् अन्वेषणम् अस्माभिः करणीयम्। ऋग्वेदस्य अध्ययनम् अनया धिया करणीयम्। यतोहि ऋग्वेदे अथर्ववेदे च बहवः शब्दाः सन्ति, ते वैदिकशब्दाः न भवन्ति, संस्कृतशब्दाः न भवन्ति। वैयाकरणानां तु तथा सामर्थ्यं वर्तते, ते सर्वं साधयन्ति, सर्वमपि संस्कृतं तेषां कृते जायेत, किन्तु भाषाशास्त्रप्रमाणैः ऐतिहासिकप्रमाणैः यदि सिद्ध्यति यद् अयं शब्दः संस्कृतशब्दः न वर्तते, किन्तु वैदिकसंहितासु अयं शब्दः प्रयुक्तः। यथा आलिगी विलिगी, उरुगुला, ताबुवा, किमीदि, तैमात, जरफरी, तुरफरी इति एते शब्दाः अथर्ववेदे आयान्ति। अथर्ववेदे तु नाना जातीनां या भाषा आसन् ताः उल्लिखिताः अपि सन्ति। अस्मिन् देशे नाना जातयः निवसन्ति, ते नाना भाषा वदन्ति इति अथर्ववेदकारः ऋषिः कथयति। अतएव बहवः तादृशाः शब्दाः वैदिकसंस्कृते सम्मिलिताः, येषाम् अन्वेषणम् अस्माभिः करणीयं। ताः भाषा का भाषा आसन् इत्यपि अन्वेषणं कर्तुं शक्यते। केचन अत्यन्तमेव प्रौढैः विपश्चिद्भिः एतादृशम् अनुसन्धानं कृतं। तस्य अनुसन्धानस्य पुनः अस्माभिः संकेतं गृहीत्वा ततः पल्लवनं कर्तुं शक्यते। तिलक महोदय महान् वैदिक पंडितः वर्तते। तस्य ग्रन्थद्वयं वर्तते, ओरायन् दि आर्किटिक् होम् ऑफ वेदास इति महान् ग्रन्थः तस्य वर्तते। महान् पंडितः आसीत् बाल गंगाधर तिलकः। तस्य ग्रन्थाः नैव अधीयन्ते, यतोहि जनाः जानन्ति यद् अयं तु राजनीतिज्ञः कांग्रेस नेता आसीत्। किन्तु मैक्स् मुलरः कथं प्राशंसत तिलकम्। मैक्स् मुलरः अकथयत् यत् महान् पंडितः अयं वर्तते। मैक्स् मुलरः पत्रं लिखितवान् वाइसरायस्य कृते, माण्डले कारागारात् अयं तिलकः मोचनीयः, यतोहि महती संभावना अस्मिन् वैदिकाध्ययनस्य वर्तते, महान् उपकारः स्यात् वेदानाम्। अतएव तिलकमहाशयं कृपया माण्डले कारागृहात् मोचयन्तु इति पत्रं मैक्स् मुलरेण लिखितं। तदनन्तरं तिलकमहाशयः माण्डले कारागारात् विमुक्तः। अनन्तरं च तेन घोषितं यदहं सम्पूर्णम् अवशिष्टं जीवनं वेदानाम् अनुशीलने एव यापयिष्यामि। पूर्वमपि तेन गहनम् अनुशीलनं कृतं वेदानाम्। अनन्तरं च ग्रन्थद्वयं तेन प्रणीतं, तेन वेदानां कालनिर्धारणं नवीनधिया कृतं, तदपि अन्वेषणीयं। तिलकस्य यत् या दृष्टिर्वर्तते ऋग्वेदकालनिर्णयविषये, किन्तु ऋग्वेदस्य यत् भाषाशास्त्रदृशा अध्ययनं वर्तते, तदपि अध्ययनं तिलकमहाशयेन विहितं। सः कथयति यत् प्राचीनदेशेषु एताः भाषाः क्वचित् प्राचीनसंस्कृतिसम्पन्नाः ये देशाः अभवन् पुरातनकाले, तेषु देशेषु या भाषाः प्रचलिताः आसन् तासां भाषाणाम् एते शब्दाः क्वचित् सन्ति। अकाडिया, चार्डिया, असीरिया इत्येतेषां देशानां भाषाणाम् असीरियन् भाषायाः, चार्डियन् भाषायाः शब्दाः क्वचित् क्वचित् अथर्ववेदे मिश्रिताः सन्ति इति तिलकमहाशयस्य निष्कर्षः वर्तते। अयं पारम्परिकः पंडितः वर्तते, धुरन्धरः उद्भटः पंडितः वर्तते। अतएव सहसा उपहासपात्रं नैव भवितुं शक्नोति अस्य मतम्। अतएव अन्वेषणं करणीयम् इति अन्वेषणाय अयं पन्था एकः वर्तते। एकः शब्दः मया अवलोकितः। ये सर्मापणि संवाद सूक्तं वर्तते अथवा पणीनां विषये यानि सूक्तानि सन्ति, तत्र बेकनाट इति शब्दः ऋग्वेदे प्रयुज्यते। अयं शब्दस्तु संस्कृते न वर्तते, सायणभाष्येऽपि संस्कृतशब्दः अयं नैव उरीकृतः इति। अतएव बेकनाट इति पणीनां या भाषा वर्तते, तस्याः भाषायाः कश्चन शब्दः वर्तते। ब्याजं गृहीत्वा यः ऋणं ददाति तादृशः वणिक्, सूदखोर वणिक्।
सूत्कोर बनियात् इत्यर्थे बेकनाट शब्द ऋग्वेदे तस्मिन् पणि विषयके सूक्ते प्रयुक्तः। सर्वथा संस्कृत शब्द अयं नास्त्येव, किन्तु ऋग्वेदे समागतः। अन्येपि शब्दाः एतादृशाः सन्ति। अतः ऋग्वेदस्य अध्ययनं भाषाशास्त्रदृशा यदि पुनः क्रियेत तर्हि अयं महान् महत्वपूर्णः अत्यन्तमेव गहनानुसन्धानस्य विषयः वर्तते। एतस्य कृते अत्यन्तमेव सुदीर्घकालिकः परिश्रमः अपेक्षते। ऋग्वेदस्य भाषाशास्त्रीयम् अध्ययनं, तत्र निरुक्तस्यापि अध्ययनं करणीयं स्यात्, प्रातिशाख्यानामपि अध्ययनं करणीयं स्यात्। ऋग्वेदस्य यानि यानि भाष्याणि सन्ति तानि सर्वाणि अध्येतव्यानि स्युः। अनन्तरं च कथं भाषा वर्तते ऋग्वेदस्य, प्रतिमण्डलं भाषा भिद्यते वा न वा, यथा पाश्चात्याः कथयन्ति यत् प्रथममण्डलं दशममण्डलं च अर्वाचीने वर्तेते। द्वितीयमण्डलात् नवममण्डलं यावत् प्राचीनतमः अंशः ऋग्वेदस्य वर्तते इति ऋग्वेदस्य ऐतिहासिकं विकासक्रमं ते निर्धारयन्ति। तया धियापि ऋग्वेदसंहितायाः साकल्येन भाषाशास्त्रदृशा अध्ययनं कर्तुं शक्यते। अतः ऋग्वैदिकभाषाशास्त्रीयाध्ययनस्य नाना पक्षाः भवितुमर्हन्ति। ऋग्वेदे संस्कृतेतरभाषाणां शब्दाः, ऋग्वेदस्य भाषायाः विकासः, भाषाशैल्याः विकासः इति बहवः पक्षाः ऋग्वेदगतभाषाशास्त्रीयाध्ययनस्य भवितुमर्हन्ति इति एका दिक् वर्तते। अन्यच्च संस्कृतं वर्तते, प्राचीनतमा भाषा वर्तते, तमिळ् भाषापि प्राचीना वर्तते। कथमा भाषा प्राचीना वर्तते इति विवादः, तस्मिन् विवादे अहं नैव पदक्षेपं करोमि, किन्तु प्राचीना तु वर्तते तमिळ् भाषापि। उभयोः सम्पर्कः सञ्जातः। तमिळ् भाषायाः केचन शब्दाः संस्कृते समागताः, संस्कृतस्य शब्दाः तमिळ् भाषायां गताः। एतद् अहं नैव ब्रवीमि, एतत्तु कुमारिल् भट्टः कथयति। कुमारिल् भट्टः महान् मीमांसकः दाक्षिणात्यः वर्तते। सः स्वयमेव श्लोकवार्तिके कथयति यत् एते शब्दाः तमिळ् भाषायाः संस्कृते समागताः सन्ति। शब्दान् उद्धरति, एते शब्दाः सन्ति। अतः तमिळ् भाषायाः केचन शब्दाः संस्कृते समागताः, तमिळ् भाषायापि संस्कृतस्य शब्दाः गृहीताः स्युः। ये तमिळ् भाषां जानन्ति, प्राचीन तमिळ् भाषाम् अध्येतुं ये शक्नुवन्ति, ये संगमसाहित्यम् अध्येतुं शक्नुवन्ति। शिलप्पदिकारं महत् महाकाव्यं वर्तते तमिळ् भाषायाः। मणिमेखले इति महत् महाकाव्यं वर्तते। यथा संस्कृते रामायणं महाभारतं, तथैव शिलप्पदिकारं मणिमेखले इति महाकाव्यद्वयं तमिळ् भाषायां वर्तते, संगमकाले विरचितं। ईसातः पूर्वशतकेषु किञ्चित् विरचितम्। अतएव संस्कृतस्य सम्पर्कः तमिळ् साहित्येन, तमिळ् भाषायाः परम्पराणां, तमिळ् साहित्य परम्परायाः सम्पर्कः संस्कृत परम्पराभिः सञ्जातः। तेन उभयोरपि कार्योपकारक भावः घटितः। अस्य अध्ययनमपि गहन अनुसन्धानधिया कर्तुं शक्यते। कानिचित् प्रमाणानि मया दीयन्ते। तौलकाप्यग्रन्थः वर्तते, तौलकाप्यग्रन्थः सानुवादः उपलभ्यते। तमिळ् भाषायाः अत्यन्तमेव प्रसिद्धः ग्रन्थः वर्तते। व्याकरणग्रन्थः वर्तते, तत्र काव्यशास्त्रस्यापि विषयाः सन्ति। प्राचीनः ग्रन्थः अयं वर्तते। तत्र नाटकानां रूपकस्य भेदाः वर्णिताः, दशरूपकभेदाः वर्णिताः, किन्तु नाट्यशास्त्रे दशरूपकभेदाः यथा वर्णिताः सन्ति, ततो भिन्नाः केचन भेदाः तत्र वर्णिताः सन्ति। तत्र लक्षणस्य कृते इलक्कणम् इति शब्दः प्रयुज्यते। तत्र काव्यस्य कृते काप्यं, तौलकाप्यम् इति नाम वर्तते ग्रन्थस्य। ते वकारस्य शुद्धम् उच्चारणं नैव कुर्वन्ति तमिळ् भाषीयाः। काव्यम् इत्यस्य कृते काप्यम् इति ते उच्चारणं कुर्वन्ति। अतः तौलकाप्यम् इति ग्रन्थस्य संज्ञा वर्तते। तौलकाप्य इति ऋषिः वर्तते, तत् प्रणीतः अयं ग्रन्थः। सः कथयति यत् अगस्त्येन यद् व्याकरणं प्रणीतं तमिळ् भाषायाः, तद् अगस्त्यकृतं व्याकरणम् उपजीव्य मया तौलकाप्यग्रन्थः प्रणीयते। अगस्त्यस्तु वैदिकः ऋषिः वर्तते। पुराणेष्वपि अगस्त्यस्य महिमा गीयते। अयम् अगस्त्यः विन्ध्याचलम् उल्लङ्घ्य
अरे भाई साहब ये बंद कर दीजिए, नहीं तो मैं ही बंद हो जाऊं। इतनी कर्कश आवाज आ रही है, वो बोलना मुश्किल है। अयम अगस्त्य, अपना माइक म्यूट करें या मैं अपना बंद करूं और आप लोगों से विदा ले लूं। अयम अगस्त्य विंध्याचलम उल्लंघ्य दक्षिणां दिशं प्रयातः इति प्रसिद्धा कथा वर्तते। तत्र अस्माभिः तमिलनाडु प्रदेशं गत्वा दक्षिण दक्षिणापथे गत्वा अगस्त्येन यत् कार्यं कृतं तस्य अध्ययनं तथा संस्कृतज्ञैर्नैव क्रियते। यतोहि तमिल भाषायाम् अगस्त्य विषये विपुलं साहित्यं वर्तते। शिलप्पदिकारं यत् महाकाव्यं वर्तते तत्रापि अगस्त्यस्य चरितं किञ्चित् वर्णितं। नाना ग्रंथेषु तमिल ग्रंथेषु अगस्त्यस्य महिमा गीयते। अतः अयम अगस्त्य केवलं वैदिक ऋषि नास्ति, यतो अयम उत्तरापथात् दक्षिणापथं प्रयातः। तत्र उत्तरापथ दक्षिणापथयोः संस्कृतिद्वयस्य समन्वयम् अयं कृतवान्। भव्यकथाः तादृश्यः सन्ति, अद्भुताः कथाः सन्ति। तमिल परम्परायाम् अगस्त्यम् अधिकृत्य अद्भुताः कथाः सन्ति, तासां संकीर्तनस्य अयं कालः न वर्तते। मया अगस्त्य विषये अन्यत् व्याख्यानं क्वचित् दत्तं, तत्र चर्चा मया कृता। तो यतोहि एक एव ऋषि अयं वैदिक ऋषि दक्षिणापथं गतवान्, तत्र वैदिकीं संस्कृतिमपि प्रचारयति स्म। तस्य दक्षिणभाषायाः तमिलभाषायाः व्याकरणमपि सुसम्बद्धम् अयं विहितवान्। अतएव तत्र तमिल संस्कृत परम्परयोः तत्र समन्वयः क्वचित् अत्यन्तं प्राचीनकालादेव प्रावर्तत इति अस्माभिः कथयितुं शक्यते। ते अगस्त्य इति शुद्धम् उच्चारणं नैव कुर्वन्ति, संस्कृतोच्चारणं भिन्नं वर्तते। तेषां कृते अगत्यम् इति ते कथयन्ति। अगत्यम् इति ग्रन्थः वर्तते व्याकरणस्य, सः ग्रन्थः तत्र प्रायः चर्चां याति तमिल परम्परासु इति। तोलकाप्ये निरुक्तस्यापि क्वचित् छाया प्रतीयते। शब्दानां निरुक्तिः कथं भवति इति, यथा या प्रणाली निरुक्त प्रणाली तोलकाप्येन गृहीता, तत्र निरुक्तग्रन्थेन तस्य परिचयः अस्माभिः ज्ञातुं शक्यते। तत्र अयं तोलकाप्य ग्रन्थः अतिकारम् इति अध्यायेषु विभक्तः। यथा संस्कृते अधिकारः शब्दः भवति, ते दकारस्य तथा उच्चारणं नैव कुर्वन्ति, अतिकारम् इति तत्र अध्यायानां संज्ञा तत्र वर्तते। तत्र रसानामपि चर्चा कृता। अष्टौ रसाः अनेन तोलकाप्येन परिकीर्तिताः। 32 व्यभिचारी भावानां भावानां वर्णनं तोलकाप्येन कृतं। केचन वैदिकाः देवाः, वैदिक देवतानां वर्णनं तोलकाप्ये प्राप्यते, शिलप्पदिकारं महाकाव्येपि प्राप्यते। किन्तु नवीनाः अपि देवाः अत्र सन्ति, यथा मुरुगन् देवः अयं शिवस्य पुत्रः वर्तते। अयं वैदिक परम्परायां शिवस्य तनयः नैव। वैदिक देवता मंडले तो शिव एव देवता तथा नास्ति, रुद्रो देवता वर्तते। एतदपि अस्माभिः प्रमाणत्वेन उदाहर्तुं शक्यते यत् दक्षिण संस्कृति उत्तरापथ दक्षिणापथ संस्कृत्योः यदा समागमः सञ्जातः, तत्रत्य शिवः यः देवता सः रुद्रस्यैव अन्यद् रूपं शिवः वर्तते इति तत्र श्वेताश्वतरोपनिषदि एतत् प्रोक्तं। यजुर्वेदेपि क्वचित् एतत् प्रोक्तम्। इयं परिवर्तिनी स्थितिर्वर्तते यद् तमिल प्रदेशे दक्षिणापथ प्रदेशे वा शिवो महान् देवः वर्तते। तो तस्य समन्वयः वैदिक देवेन रुद्रेण सह कृत्वा उभौ अपि देवौ एकौ एव वर्तते, एका एव देवता इयं वर्तते इति तैः कथितम्। अयं समन्वयः तमिल संस्कृतेरपि वैदिक संस्कृत्या सह सञ्जातः इति। एवमेव श्रीकृष्ण भक्तेः प्रचारः तमिलनाडु प्रदेशे सञ्जातः।
कृष्ण भगवते विचारः सञ्जातः। अत्र शिलप्पदिकारे महाकाव्ये श्रीकृष्णस्य भक्तौ क्वचित् गीतानि गीयन्ते इति वर्णनं विहितम्। इन्द्रस्य वर्णनं कृतं। जय इन्द्रस्य यः पुत्रः वर्तते जयन्तः, तस्य वर्णनं विशद्य प्रस्तूयते तमिल साहित्ये। इन्द्रपुत्रस्य जयन्तस्य वर्णनम् अत्यन्तमेव विस्तरेण तत्र प्रस्तूयते। तमिल परंपरायाम् अन्येपि ग्रन्थाः बहवः सन्ति यत्र पुराणानां प्रभावः परिलक्ष्यते। पुराणग्रन्थाः अपि प्रणीताः सन्ति। तत्र वीरचोलीयम् इति ग्रन्थः वर्तते, अलङ्कारशास्त्रग्रन्थः वर्तते, व्याकरणग्रन्थः वर्तते। तत्र संस्कृतव्याकरणस्य काव्यशास्त्रस्यापि प्रत्यक्षः प्रभावः अस्माभिः ज्ञातुं शक्यते। अतः तमिलभाषायाः साहित्ये अत्यन्तं प्राचीनकालात् मध्यकालं यावत् तमिलभाषायाः साहित्ये संस्कृतभाषायाः प्रभावः, संस्कृतभाषायामपि तमिलभाषायाः तमिलपरम्पराणां च प्रभावः इति उभयथा आदानं प्रदानं वर्तते। संस्कृतेन केवलं प्रदत्तं अन्याभ्यः भाषाभ्यः अन्याभ्यः संस्कृतिभ्यः किमपि न गृहीतम् इति तु प्रायो वाद एव स्यात्, इति तु मिथ्यैव वार्ता स्यात्। यतोहि प्रमाणे यदि भाषा साहित्यं वा विकसति, बह्व्यः अन्याः भाषाः सन्ति, तर्हि ताभिः अन्याभिः भाषाभिः अन्यैः साहित्यैः सह सम्पर्कः न भवेत्, आदानं प्रदानं न भवेत् इति तु सम्भाव्यते एव नहि। अत एव पालीभाषया प्राकृतभाषयापि सम्पर्कः संस्कृतस्य अभवत्। परवर्तिनि काले अपभ्रंश भाषयापि संस्कृतस्य सम्पर्कः सञ्जातः। केचन कवयः अपभ्रंश कविभिः प्राकृतकविभिः प्रभाविताः इति अस्माभिः अनुमातुं शक्यते। संस्कृतस्य महान् प्रभावः प्राकृतसाहित्यपरम्परायां परिलक्ष्यते इति। भारतम् अतिप्राचीनकालादेव बहुभाषी देशः यतोहि अभवत्। अत एव भाषाणां पारस्परिकः सम्पर्कः आसीत्, साहित्यानामपि पारस्परिकः सम्पर्कः आसीत्। तथैव कन्नडभाषायाः यत् साहित्यं वर्तते तत्रापि आदानं प्रदानं क्वचित् अस्माभिः अवलोक्यते। तत्र काव्यशास्त्रस्य ग्रन्थः वर्तते, कन्नडभाषायां सुविदितः ग्रन्थः वर्तते काव्यालङ्कारग्रन्थः। स दण्डिनः काव्यादर्शम् उपजीव्य प्रणीतः, किन्तु नवीनाः अलङ्काराः तत्र सन्ति इति कविराजमार्ग इति ग्रन्थस्य नाम वर्तते। ये कन्नडभाषाम् अध्येतुं शक्नुवन्ति तैः अयं ग्रन्थः अध्येतव्यः, यतोहि अनुवादः नास्ति। सर्वथा दण्डिनः काव्यादर्शः तेन न अनुवृतः, मौलिक्य उद्भावनाः तेन कृताः सन्ति। कन्नडभाषायाः उदाहरणानि दत्तानि साहित्यस्य। अत एव यत् नवीनं सञ्जातं संस्कृतपरम्पराणां प्रभावम् उपजीव्य अन्यासु भाषासु तेन पुनरपि संस्कृते क्वचित् परिवर्तनं जातं। वस्तुतः मध्यकालानन्तरं तु संस्कृते तादृशानि परिवर्तनानि बहूनि सञ्जातानि। नवीनानि छन्दांसि संस्कृते प्रादुर्भूतानि। जयदेवस्य गीतगोविन्दे यत् चौपाई छन्दः अस्माभिः कथ्यते, तादृशः पुरातनं छन्दः यत् आसीत् तस्य ग्रहणं जयदेवेन कृतं। विहरति हरिरिह सरसवसन्ते सा विरहे तव दीना, माधव मनसि विशिख भयादिव, भावनया त्वयि लीना। अयं छन्दः संस्कृतस्य यानि वर्णिकवृत्तानि सन्ति, यानि पारम्परिकानि छन्दांसि सन्ति, तेषु एतादृशः छन्दः पूर्वं नैव परिगणितः। परस्तात् लोकभाषासु एतानि छन्दांसि प्रादुर्भूतानि, संस्कृते एतानि आगतानि। तो संस्कृतेन लोकभाषाभ्यः गृहीतं, बहु गृहीतं। संस्कृतेन सर्वाभ्यः भारतीयभाषाभ्यः बहु प्रदत्तम्। एवमेव स्वस्था प्रक्रिया भवति। यदि केवलं प्रदीयते न किमपि गृह्यते तदा तु विकासः न स्यात्। तो ग्रहणेन प्रदानेन च विकासः भवति। एवमेव भारतीयभाषाणां भारतीयसाहित्यानां विकासः सञ्जातः। अतएव मलयाळं भाषया, कन्नड भाषया, तमिल भाषया संस्कृतस्य प्राचीनकालादेव यः सम्पर्कः आसीत्, तेन भाषाणां साहित्यानां च विकास दिशा उन्मीलिता इति अस्माभिः कथयितुं शक्यते। बहूनि प्रमाणानि अस्माभिः प्राप्यन्ते। केचन तादृशाः महान्तः सन्तः दार्शनिकाः सञ्जाताः
ये उभय भाषयोः रचनां कुर्वन्ति। यथा वेङ्कटाध्वरिः महान् रामानुजदर्शनस्य महान् दार्शनिकः वर्तते। तमिळ् भाषायामपि ग्रन्थाः अस्य सन्ति। संस्कृतस्य तु महान् कविः वर्तते एव। एवमेव घटिका संप्रदाय चतुर्थे शतके घटिका संप्रदायः प्रादुर्भूतः। अस्मिन् संप्रदाये तमिळ् भाषायाः ग्रन्थानां संस्कृत भाषायाः ग्रन्थानां च पारस्परिकः विमर्शः तुलनात्मकधिया क्रियते स्म इति परम्परा तत्रैव वर्तते। अतः एतादृशम् आदानप्रदानम् अत्यन्तं प्राचीनकालादेव प्रचलति स्म। वेङ्कटाध्वरिः वर्तते, अयं तु परवर्ती महाकविर्वर्तते, विश्वगुणादर्श चम्पूः अनेन प्रणीता। तेन रामानुजदर्शनस्य यद् विवेचनं कृतं विश्वगुणादर्श चम्पां, तत्र असौ लिखति यत् रामानुजमतानुयायिभिः तमिळ् भाषायाः यादृशं प्रोत्साहनं कृतं तत्तु अत्यन्तमेव प्रशंसनीयं वर्तते। संस्कृतस्य महान्तः पण्डिताः सन्ति, किन्तु तमिळ् भाषायां रचनामपि कुर्वन्ति, तमिळ् भाषायाः तत्र व्यवहारमपि कुर्वन्ति। यतोहि अयं देशः अस्माकं तमिळ् देशः वर्तते, तत्रत्या भाषा तैः गृहीता संस्कृतपण्डितैरपि इति प्रशंसाम् असौ करोति इति। वेङ्कटाध्वरी यः महान् कविर्वर्तते, तस्य साहित्येपि तमिळ् भाषायाः महिमा गीयते, तमिळ् भाषायाः प्रभावोऽपि तत्र वर्तते। विशिष्य षट्कोपयतिः महान् तमिळ् ऋषिः कश्चन वर्तते, तस्य महान् महिमा गीयते। तो तस्य ग्रन्थाः वेदवत् तत्र पूज्यन्ते। तो षट्कोपयतेः ग्रन्थानाम् अनुवादः तमिळ् भाषातः प्राचीनकाले विहितः सञ्जातः। अस्य षट्कोप मुनेः अत्यन्तमेव मुग्धभावेन प्रशंसा कृता वेङ्कटाध्वरिणा इति काचन परम्परा वर्तते। अण्डाल इति भक्तकविः काचन प्रादुर्बभूव नवमशतके। यथा अस्माकं राजस्थान प्रदेशे मीरातोपि 500 वर्षाणि प्राक् अण्डाल इति महती कृष्णभक्तकविः प्रादुर्भूता। महान् महिमा अण्डाल भक्तकवेः वर्तते। कविशब्दः स्त्रीलिङ्गेपि भवति, पुल्लिङ्गेपि भवति, अतएव कवेः इति। अण्डाल या महिला वर्तते तस्य कृते अहं कथयामि। तो भक्तकविरियं वर्तते, अण्डाल ऋषिः वर्तते, तस्य विषये संस्कृते प्रचुरं साहित्यं लिखितं। संस्कृतसाहित्यस्य इतिहासः पाठ्यते, इतिहासः अधीयते, किन्तु अण्डालमधिकृत्य संस्कृते ये ग्रन्थाः सन्ति तेषां तत्र उल्लेखः न भवति। संस्कृते गोदा इति अस्याः नाम वर्तते। तत्र गोदापरिणयनाटकम् इति अस्य कृष्णेन यः परिणयः सञ्जातः, यथा मीरा कृष्णमेव परिणिनाय कृष्णेव मम वरः इति मीरा भक्तधिया चिन्तयति स्म, तथैव इयं गोडाल महिला अपि भक्तकविरासीत्। तो कृष्णेन अस्य परिणयस्य वर्णनं गोदा परिणय नाटके विहितं वर्तते। गोदा परिणय चम्पूः इति चम्पूकाव्यमपि श्रीनिवासाचार्य प्रणीतं प्राप्यते। काव्यद्वयं वर्तते, गोदा परिणयः, गोदा परिणय चम्पूः। गोदा परिणय नाटकं भिन्नं वर्तते। गोदा प्रपत्तिः इति काव्यं भिन्नं वर्तते। गोदा मङ्गलशासनम् इति काव्यं भिन्नं वर्तते। इयं या गोदा वर्तते ताम् अण्डाल या वर्तते ताम् अधिकृत्य बहवः ग्रन्थाः संस्कृते प्राप्यन्ते। एतादृशा महिमा अस्याः वर्तते। गोदा मज्जन वैभवम् इत्यपि ग्रन्थः रङ्गराज प्रणीतः प्राप्यते। एते संस्कृतग्रन्थाः सन्ति, नाटकग्रन्थाः सन्ति, चम्पूग्रन्थाः सन्ति, अण्डालमधिकृत्य गोदामधिकृत्य वा प्रणीताः। अतएव इयं परम्परा वर्तते। तस्याः परम्परायाः अपि समादरः अस्माभिः करणीयः। तेन इंटरडिसिप्लिनरी शोधकार्यस्य दिशा उन्मीलिता स्युः। नानाभाषाणां साहित्ये यथा पारस्परिकः सम्पर्कः सञ्जातः, तेन नवीना दिशा उन्मीलिता इति अस्माभिः ज्ञातुं शक्यते। इति अन्यः महान् रचनाकारः उभयोरपि भाषयोः षडक्षरी देवः सञ्जातः। अयं कर्नाटक प्रदेशीयः आसीत्। कन्नड़ भाषायाः साहित्यकारः वर्तते। अयं प्रायशः 16 शतके प्रादुर्भूतः। चिक्कदेवराय इति कश्चन राजा आसीत्, नृपतिः आसीत्। तस्य आश्रये अयं षडक्षरी देवः प्रादुर्बभूव। अनेन काव्यशास्त्रग्रन्थाः अपि प्रणीताः।
कविकर्णरसायनं नाम ग्रन्थः अनेन प्रणीतः। कन्नड भाषायामपि एतस्य ग्रन्थाः सन्ति। एक एव कविः तमिल भाषायां संस्कृत भाषायां प्रगल्भते, ग्रन्थान् रचयति, तेन पारस्परिकः सम्पर्कः सञ्जायते उभयोरपि भाषयोः। तो तमिल भाषायां यदा रचनां करोति तदा किञ्चित् अन्यत् वैशिष्ट्यं, संस्कृत भाषायां यदा रचनां करोति तदा किञ्चित् अन्यत् वैशिष्ट्यं, किन्तु उभयोरपि तारतम्यकम् अस्माभिः अध्ययनं, तुलनात्मकम् अध्ययनं कर्तुं शक्यते। तो भाषाविशेषेण रचना कथं प्रभाविता भवति इत्यपि अध्ययनस्य अत्र विषयः, नवीनः विषयः उन्मीलति। यतो हि अत्यन्तमेव प्राचीनकालात् आधुनिककालं यावत्, यतो हि भारतदेशः बहुभाषी देशः सनातनकालादेव आसीत्। अतएव नानाभाषासु प्रगल्भमानाः जनाः अत्र निवसन्ति स्म। एक एव जनः नानाभाषासु लिखति। ये महाकवयः ते एकस्यामेव भाषायां रचनां नैव कुर्वन्ति। राजशेखरेण तु महाकवेरिदमेव लक्षणं विहितं यत् यः नानाभाषासु कवयति स महाकविः। कालिदासः संस्कृतस्य महाकविः इति कथ्यते, किन्तु प्राकृतस्य छन्दांसि तेन प्रणीतानि गाथाः तेन प्रणीताः सन्ति। ईसी चुम्बी आई भमरे मऊकर सुमार केसर सिहानी ओदन सहन्ति द माना ओपमदाओ। प्राकृत गाथा वर्तते। अभिनव महु लोलुवो भवन तह परिचुंबिय चुव मंजरीये कमल वसई मेत्त निवृतो मऊगर विम हरिओसि एणम कहम। प्राकृत गाथा वर्तते। अस्माभिः प्राकृतस्य अध्ययनं न क्रियते। तेन प्राकृत भाषायां यः लयः वर्तते, प्राकृतस्य यत् छन्दः वर्तते, तस्य अभ्यासः न भवति। किन्तु कालिदासेन तु संस्कृते न गाथा लिखिता, सा गाथा तु प्राकृते वर्तते। अतः प्राकृत भाषायाः यद् वैशिष्ट्यं तत्र समागतम्। अपभ्रंशेऽपि गाथा गीतानि वा सन्ति विक्रमोर्वशीये, कालिदासस्य विक्रमोर्वशीये। एक एव कालिदासः संस्कृते प्राकृते अपभ्रंशे च कवयति। तेन पृथक् पृथक् भाषासु तस्य किमपि वैशिष्ट्यं वर्तते इति अस्माभिः अत्र अवलोक्यते। एतादृशाः बहवः रचनाकाराः सन्ति, साहित्यकाराः सन्ति, अतिप्राचीनकालात् आधुनिककालं यावत्, ये नानाभाषासु प्रवीणाः सन्ति, नानाभाषासु कवयन्ति। तेषां साहित्यम् अनया धिया अस्माभिः अध्येतुं शक्यते। अन्यः एकः यः विषयः महत्वपूर्णः विषयः भवितुम् अर्हति, सः विषयः संस्कृतकवीनां समकालिकः बोधः। अयं नवीनः विषयः भवितुम् अर्हति। कंटेम्पररी सेंसिबिलिटी इन ए पोएट। प्राचीनं कथानकम् आदाय कविः काव्यं करोति, किन्तु केवलं प्राचीनां कथां कथयितुं तु काव्यं नैव करोति। यदि रामायणम् आश्रित्य अहं नाटकं लिखामि, तत्र यादृशं कथानकं, यादृशं वस्तु वाल्मीकिये रामायणे वर्णितं, तादृशमेव अहं केवलं वर्णयामि, तर्हि मम किं तत्र? यदि किञ्चित् तत्र अहं स्वकीयाम् उद्भावनां नैव करोमि, तर्हि मम प्रतिभायाः किं वैशिष्ट्यं? स्वकीयाम् उद्भावनां यदि अहं करोमि, तर्हि मम समकालम् उपजीव्य अहं करिष्यामि। मम समकाले मदीये समये या स्थितयः सन्ति, तासां तत्र प्रतिफलनं यथा भवेत्, तथा अहं रामकथा व्याजेन स्वकीयस्य समयस्य वर्णनम् अहं करिष्यामि। सर्वे कवयः एवमेव कुर्वन्ति। कालिदासः रघुवंशे यदि रघुवंशस्य कथानकं यदि विरचयति, तर्हि तस्य समकाले या स्थितयः सन्ति, सामाजिक्या स्थितयः सन्ति, या संस्कृतिः तस्य समकालिकी वर्तते, तासां परिचयः असौ रामकथाद्वारेण, रघुवंशकीर्तनद्वारेण कारयति। अन्यथा तु किं नाम महत्त्वं स्यात्? यथा पुराणेषु रघुवंशः वर्णितः, तथैव यदि केवलं वर्णनं करोति। यस्मिन् महीं शासति मानिनीनां निद्रां विहारार्धपथे गतानां वातोऽपि नासं संशयदंशुकानि को लम्बयेदाहरणाय हस्तम् इति अयोध्यायाः शून्य राजपथानां, निशीथकाले शून्य राजपथानां वर्णनं कालिदासेन कृतं।
तत्र काचन वाणिनी वर्तते, सा राजपथे एव प्रसुप्ता। ये का वाणिनी, केयं वाणिनी इति अनुसन्धानं करणीयं। का बंजारन वा स्यात्, कापि घुमन्तु जाते महिला वा स्यात्, यायावर जातीया काचन महिला स्यात्, सा भ्रमति, रात्रौ अपि भ्रमति, सा राजपथे एव प्रसुप्ता। तस्या मनसि भयं नास्ति, यतो हि इयं रघोः राजधानी वर्तते अयोध्या। तो वातोपि मम अंशुकं नैव संशयेत्, कस्यचित् जनस्य स्पर्शं कर्तुं तु साहसः कथं स्यात् इति एतादृशी सामान्यजनानां निर्भयता वर्तते रघो शासनकाले इति कालिदासेन वर्णनं विहितम्। किंतु वाणिनी शब्दस्तु तत्र प्राचीने संस्कृते तथा वैदिक संस्कृते वा तथा न प्रयुज्यते। केयं वाणिनी इति तत्र अस्माभिः गवेषणा करणीया। एवमेव बहवः शब्दाः, नवीनशब्दाः कालिदासेन सञ्चारिताः। नवीनायाः स्थितयः कालिदासस्य समये आसन्, ताः स्थितिः उपजीव्य कालिदासेन नवीनाः शब्दाः सञ्चारिताः संस्कृते। तो समकालिक्याः याः स्थितयः कालिदासस्य काले आसन्, तासां निरूपणम् अयं करोति। हयङ्गवीनमादाय घोषवृद्धान् उपस्थितान्। हयङ्गवीन शब्दः तु इतः कालिदासात् पूर्वं मया न अवलोकितः, गवेषणं करणीयं। कुतः अयं शब्दः आगतः? नेनु इति भाषायां यत् कथ्यते, ताजा मक्खन इति यत् कथ्यते, तस्य कृते हयङ्गवीन शब्दस्य प्रयोगः कालिदासेन कृतः। नवनीतं न लिखितं, घृतमपि न लिखितं। किंचित सर्वथा सद्य साधितं घृतं वा स्यात्, नेनु इति वा स्यात् इति तस्य कृते हयङ्गवीन शब्दस्य प्रयोगः। किन्तु इयं परंपरा कालिदासस्य कृते प्रचलिता आसीत् इति अस्माभिः अनुमातुं शक्यते। यत् यदा कश्चन महत्वपूर्णः व्यक्तिः ग्रामे समायाति, राजा वा समायाति, मंत्री वा समायाति, तदा ये घोषवृद्धाः भवन्ति ते हयङ्गवीनं कस्मिंश्चित् पात्रे आदाय तस्य स्वागतं कुर्वन्ति। अस्माकं वैदिक साहित्ये मधुपर्क समर्पणं भवति, अर्घ्यप्रदानं भवति। ते हयङ्गवीनम् आदाय स्वागतं क्रियते इति तु नवीनैव प्रथा वर्तते। इयं तु वैदिकी प्रथा न स्यात्, कालिदासस्य काले प्रचलिता स्यात्, रघोः काले प्रचलिता न स्यात्। तो समकालिकी स्थितिर्वर्तते। भव्य तादृश्य स्थितयः प्रसंगाः वा कालिदासेन स्फोरिताः, येषु तस्य समकालः प्रतिबिम्बति। सतीमपि ज्ञाति कुलैः संशयां जनोन्यथा भर्तिमतीं विशंकते। अतः समीपे परिणेतुरिष्यते, प्रिया प्रिया वा प्रमदा स्वबन्धुभिः। अत्र समकालिकी स्थितिर्वर्णिता। वैदिक काले तु एतन्न भवति स्म। यद् सती वर्तते तस्या कृते दूषणं ददति जनाः, मूर्खा जनाः, संकुचितबुद्धिः जनाः दूषणं ददति। सती अपि यदि वर्तते तर्हि ये जनाः सन्ति तां दूषयन्ति इति कालिदासः कथयति। वैदिक काले तु न अयं भवेत्। अत्र दुष्यन्तस्य काले तु कदाचित् न भवेत्। कालिदासस्य काले कदाचित् स्यात् इयं स्थितिः। यदा परवर्ती समाजस्तथा किंचित किंचित पतितः संजातः, तो स्त्रियः कृते तथा दूषणं जनाः ददति। अत्यन्तं साध्वी नारी वर्तते, किन्तु यदि पितुर्गृहे आगत्य निवसति, पति प्रतारयति, पत्या परित्यक्ता, तस्याः कः दोषः? दुष्यन्तेन शकुन्तला यदि परित्यक्ता तो शकुन्तलायाः कः दोषः? ये पुरुषाः सन्ति ताः स्त्रियः परित्यजन्ति, स्त्रियः साध्व्यः सन्ति, किन्तु जनाः स्त्रियः प्रति दूषणं ददति, पुरुषान् नैव दूषयन्ति। इयं स्थितिर्वर्तते, इयं समकालिकी स्थितिर्वर्तते। एतेन कालिदासस्य समकालिकस्थितीनां चित्रणं प्रकारान्तरेण कथं कालिदासेन क्रियते इति अस्माभिः अन्वेषणं कर्तुं शक्यते। पुरातनं कथानकं गृहीतं, किन्तु स्वकीयः समाजः, स्वकीया समकालिकी संस्कृतिः तत्र चित्रिता। भारवेर्महाकाव्यं किरातार्जुनीयं वर्तते। तत्र तेन द्रौपदी कथयति, परैस्तुदन्य कैवापहारयेन् मनोरमाम् आत्मवधूमिव श्रियम्। त्वां विहाय तादृश अन्य कश्चन जन कः स्यात् यः मनोरमाम् आत्मवधूमिव श्रियं परै अपहारयेत् इति भारवी द्रौपद्याः मुखात् तत्र कथयति। मम स्वरः श्रूयते वा न वा?
तो अत्र कश्चन उपालम्बं करोति यद् बहूनां जनानां वीडियो तत्र स्थगितं जातं, भवतां वीडियो मध्ये समस्या वर्तते इति मां दूषयति असौ, अहं किं करोमि? अस्तु, भारवी द्रौपद्याः मुखाद् यत् युधिष्ठिरं प्रति उपालम्बं प्रददाति, इयं भारवी स्थितिरत्र वर्णिता। अच्छा है गुरुजी, सम्यक् श्रूयते। तो भारवे किंचित पूर्वं गुप्त शासकः रामगुप्तः प्रादुर्बभूव। चतुर्थ पंचम शतके रामगुप्तः, तस्य अनुजः चंद्रगुप्तः, रामगुप्तस्य पत्नी ध्रुवस्वामिनी। शकराज्ञा रामगुप्तस्य पाटलिपुत्रे आक्रमणं विहितम्। शकराजा अत्यन्तमेव पराक्रमशीलः प्रतापी वर्तते, आतंककारी वर्तते। रामगुप्तः भीतः। शकराज्ञा कथितं यत् स्वकीया पत्नी मह्यं देया। ध्रुवस्वामिनी अत्यन्तं सुन्दरी वर्तते। असौ रामगुप्तः स्वकीयां वधूं शकराज्ञे दातुं सहमतिं प्रददात् आत्मरक्षायै। चंद्रगुप्तः इदं नैव सेहे। स्वकीयायाः भ्रातृजायायाः शीलं रक्षितुम् असौ स्त्रियः वेषं धृत्वा श्वीकायां तत्र ध्रुवदेव्याः स्थाने श्वीकायां गत्वा शकराजानं हतवान् इति कथानकं वर्तते। एतत् कथानकम् उपजीव्य विशाखदत्तेन देवी चंद्रगुप्तं नाटकं प्रणीतं। तत् नाटकं तु विलुप्तं, किन्तु तस्य नाटकस्य उद्धरणानि बहूनि प्राप्यन्ते। तानि उद्धरणानि संकलय्य तस्य नाटकस्य समग्रं कथावस्तु अत्र एकसूत्रतया ज्ञातुं शक्यते यत् किं कथावस्तु तत्र वर्तते। इदं कथावस्तु तत्र वर्तते। एतदेव कथावस्तु उपजीव्य प्रसादेन ध्रुवस्वामिनी नाटकं हिंदी भाषायां प्रणीतं। महान् नाट्यकारः जयशंकर प्रसादः, तेन महत् अध्ययनं कृतं। संस्कृतसाहित्यस्य एतादृशं गहनम् अध्ययनं जयशंकर प्रसादेन कृतं। तेन सर्वे सन्दर्भाः तत्र प्रदत्ता। ध्रुवस्वामिन्याः भूमिकायां शिलालेखेषु रामगुप्तस्य क्वचित् कथम् उल्लेखः प्राप्यते। ध्रुवस्वामिनी नाम नास्ति, तत्र ध्रुवदेवी नाम प्राप्यते। विशाखदत्तस्य देवी चंद्रगुप्तेपि ध्रुवदेवी नाम वर्तते। तत् अत्यन्तमेव रोमाञ्चकं कथानकम् एतद् वर्तते। किन्तु ततः किञ्चित् परस्तादेव भारवी प्रादुर्भूतः। अयं भारवी जानाति यद् एतादृशाः राजानः मम समये अथवा मम समयात् किञ्चित् प्रागेव प्रादुर्भूताः, ये स्वकीयां पत्नीमपि शत्रवे दातुं सन्नद्धाः भवन्ति। एतादृशाः भीरवः राजानः मम समये सन्ति। तान् क्षत्रियान् उद्बोधयितुं किरातार्जुनीयं महाकाव्यं भारवी प्रणयति। कथानकं तु अर्जुनस्य तत्र गृहीतं। किरात अर्जुनयोः युद्धस्य कथानकं महाभारतात् गृहीतं, किन्तु समग्रेपि महाकाव्ये क्षत्रिय जाति कथं पतिता जाता, तो तस्या क्षत्रिय जातेः उद्बोधनं कृतं। ज्वलितं न हिरण्यरेतसं चयमास्कन्दति भस्मसां जनः इति कथयति द्रौपदी। ज्वलितं हिरण्यरेतसम् अग्निं कश्चन आस्कन्दितुं नैव साहसं करोति, किन्तु यद् शमं यातः यः अग्निः वर्तते, भस्मभूतः यः अग्निः वर्तते, तस्य भस्मम् आस्कन्दन्तः जनाः यान्ति। तो अस्माकं क्षत्रियाः ते ज्वलितस्य हिरण्यरेतसः सदृशाः भवेयुः, अग्निना तुल्यास्ते भवेयुः। अत्यन्तमेव ओजस्वी संबोधनानि समग्रेपि किरातार्जुनीये वर्तन्ते। अहं मोक्षं नैव कामये, अहं तु शस्त्रग्रहणेन युद्धं करिष्यामि। तपोरतं अर्जुनं ते ऋषयः प्रबोधयन्ति यत् एतादृशः तपः क्रियते तर्हि शस्त्रधारणं किमर्थं क्रियते। तो अर्जुन कथयति शस्त्रं नैव तत्र अहं जिहासु, अहं तु शत्रोः पराभवाय तपः करोमि। तो तपः अतः प्रकर्षाय विधिर्विधेयः, प्रकर्षतन्त्रा हि रणे जयश्री। एतदपि क्षत्रियाणां कृते संबोधनं। प्रकर्षाय कृते अस्माभिः क्षत्रियैः विधिः विधेयः, प्रकर्षा विधेयः। अस्माकं प्रकर्ष अस्माकं प्राबल्यं कथं जायेत इति क्षत्रियाः तथा सन्नाहं कुर्वन्तु इति समग्रेपि महाकाव्ये आद्यन्तं भारवे सन्देशः वर्तते। तथा तेन समग्रमपि कथानं तथा सूत्रितम्। अर्जुनस्य चरित्रमपि तथैव तेन चित्रितं। महाभारते तादृशाः प्रसङ्गाः न सन्ति। अर्जुनः कथं युध्यति,
शिवेन सह कथं युध्यति। शिवस्तु किरातवेषधारी यः शिवः वर्तते स स्वकीय माया तस्य सर्वाणि अस्त्राणि शस्त्राणि निगीलति। प्रत्येकं शस्त्रं तस्य व्यर्थं जायते, किन्तु साहसं नैव उज्झति। किमपि शस्त्रं तस्य नास्ति और किरातः निरन्तरं तस्य कृते प्राबल्यं प्रकटयति, किन्तु अन्ततः प्रबलेन मुष्टिना तथा वक्षस्थले किरातः तेन प्रहरतः, येन विचलितः सञ्जातः, शिवोऽपि विचलितः सञ्जातः, तेन शिवः प्रसन्नः। तपसा न तथा मुदमस्य ययौ भगवान् यथा विपुलसत्त्वतया इति भारवी तत्र कथयति। तपस्या तपसा तथा शिवः न प्रमुदितः, यथा एतादृशः साहसः यत् सर्वाणि अस्त्राणि मम अनेन निगीर्णानि, किमपि अहं रिक्तहस्तोऽस्मि तथापि हस्ताभ्याम् अहं युध्यामि अनेन सह इति मुष्टिना प्रहारं कृत्वा तथा जघान यत् तस्य मुष्टेः बलम् अनुभूतं किरातवेषधारिणा शिवेन, तेन प्रसन्नः सञ्जातः। एतादृशं बलं सञ्चेयम्। यदि ईश्वरोऽपि यदि युद्धाय आयाति तर्हि तस्मिन्नपि प्रहारः तथा रिक्तहस्तेनापि कर्तुं शक्येत इति भारवे तत्र सन्देशः वर्तते। तस्य भारवे काले क्षत्रियजाति निस्तेजस्का जाता, क्षात्रं तेजः क्षीयते स्म। अतः भारविणा समग्रमपि महाकाव्यं स्वकीयस्य समकालस्य तत्र स्थितिः संग्रह्य क्षात्रं तेजस्य पुनरुद्दीपनाय प्रणीतम् इति समकालिकः बोधः समग्रेपि किरातार्जुनीये संक्रान्तः। प्रतिश्लोकम् अध्ययनं कृत्वा कथं समकालिकः बोधः महाकाव्येषु संक्रामति प्रतिबिंबति इति अस्माभिः अन्वेषणं करणीयं। माघे तु महती संभावना वर्तते। माघस्य ग्रामजीवनं, कृषकाणां वर्णनं, तत्र महिलानां वर्णनं, ग्राममहिलानां वर्णनं, सैनिकानां वर्णनं, प्रहरे यथा प्रहरी स्वकीयस्य पर्यायस्य अन्ते कथं प्रतीक्षते अन्यं प्रहरिणं, प्रहरकमपनीय स्वं निदिद्रासतोच्चैः प्रतिपदमुभूयितः केनचित् जाग्रहीति मूरविशदवर्णां निद्रया शून्यशून्यां ददमपि गिरमन्तर्बुध्यते नो मनुष्यः। अयं यः प्रहरी वर्तते यस्य पर्यायः इदानीम् आगतः सः सुप्यति, यस्य पर्यायः समाप्तः सः पहरेदार सः प्रहरी तां जागरयति, असौ न बुध्यति। कथं जागरयति कथं न बुध्यति इति अत्यन्तमेव स्वभावोक्तिपूर्णं चित्रणं कृतं। वणिजां कथं व्यवहारः भवति, कथं ते आपणानि उद्घाटयन्ति इति माघेन चित्रणं कृतं। तो माघे समकालिकबोधः अत्यन्तमेव सूक्ष्मः वर्तते। विस्तरशः तेन समकालिकीनां स्थितीनां चित्रणं कृतम् इति माघस्य वा भारवेर्वा श्रीहर्षस्य वा महाकाव्यानाम् अस्माभिः एतेषु महाकाव्येषु समकालिकबोधधिया अध्ययनं कर्तुं शक्यते। अयं विषयः भवितुमर्हति। केवलं बृहत्त्रयी एव महाकाव्येषु न वर्तते संस्कृते। इयमपि भ्रान्ता धारणा यत् संस्कृतभाषायां काचन बृहत्त्रयी वर्तते। इयम् अस्माकं परम्परायां क्वचिदपि नैव वर्णिता यत् एतानि त्रीणि महाकाव्यान्येव श्रेष्ठानि सन्ति, अन्यानि महाकाव्यानि अवराणि सन्ति इति केनापि न कथितम्। एवं तु मूर्खतापूर्णः विचारः वर्तते। परस्तात् आङ्ग्लानां शासनकाले केनचित् प्रचारितः। यथा हिन्दीभाषायां बृहत्त्रयी पन्तप्रसाद निराला इत्येतेषां वर्तते, तथैव संस्कृते अपि बृहत्त्रयी भवतु इति केनचित् मूर्खेण अयं प्रवादः प्रचारितः यत् किरातार्जुनीय शिशुपालवध नैषध काव्यानि बृहत्त्रयी सन्ति। मम समीपे प्रायशः 25 महाकाव्यानां सूची वर्तते। तानि महाकाव्यानि क्वचिदपि न्यूनानि न सन्ति। 19-20 का भी फर्क नहीं कह सकते। तत्र कविकर्णपूरस्य पारिजातहरणं यत् महाकाव्यं, नीलकंठ दीक्षितस्य तत्र शिवलीलार्णव महाकाव्यं, गंगावतरणं महाकाव्यं वा स्यात्। एतादृशी काव्य समृद्धिस्तत्र वर्तते। कालिदासेन तुलनां कर्तुं शक्यते नीलकंठ दीक्षितस्य। तादृशी वेदर्भिरीति, तादृशी सरसकल्पना, तादृशः उन्मेषः प्रतिभायाः अस्माभिः नीलकंठे दीक्षिते अवलोकितुं शक्यते। अयं तु 17 शतकभवः कविर्वर्तते। अतएव महाकाव्यानि अन्यान्यपि बहूनि अत्यन्तमेव श्रेष्ठानि सन्ति।
तो माघादनन्तरं श्रीहर्षादनन्तरं श्रेष्ठं महाकाव्यं न प्रणीतम् इति या भ्रान्ता धारणा क्वचित् क्वचित् पण्डितपरम्परायामपि प्रचारिता, सा उपनिवेशकाले औपनिवेशिकशासने प्रचारिता। संस्कृतस्य पारम्परिकाः पण्डिताः अपि अनया भ्रान्तधारणया प्रभाविताः। बलदेव उपाध्याय सदृशाः अपि पण्डिताः अनया धारणया प्रभाविताः। ते अपकर्षकालं कथयन्ति। दशमशतकादनन्तरं यानि नाटकानि महाकाव्यानि वा विरचितानि तेषाम् अवधिं ते अपकर्षकालं व्यपदिशन्ति। अयं तु वस्तुतः विचारः भ्रान्तः वर्तते। यतोहि दशमशतकादनन्तरं संस्कृते बहूनां नवीनां विधानानां नवीनानां प्रयोगाणां प्रचारः सञ्जयति। यथा गीतगोविन्द सदृशं काव्यं प्रणीतम् एकादशे शतके, राजतरङ्गिणी सदृशं महाकाव्यं प्रणीतम्। अद्भुतं महाकाव्यं वर्तते। कीदृशी प्रतिभा वर्तते कल्हणस्य। महान् कविर्वर्तते, किन्तु समग्रस्य इतिहासस्य, कश्मीरस्य इतिहासस्य वर्णनं महाभारतवत् करोति। नवीनं महाभारतं तेन प्रणीतम् इति ऐतिहासिक महाकाव्य विधायां बहवः ग्रन्थाः संस्कृते नवीनाः प्रणीताः। मुगलकाली की स्थितिरपि येषु वर्णिता। अक्बरमाश्रित्य संस्कृते काव्यानि सन्ति, जहांगीरमाश्रित्य काव्यानि सन्ति। जहांगीरनामा वर्तते। इयं संस्कृतस्य यत् परवर्ती विकासः अयं यः संस्कृतस्य परवर्ती विकासः सञ्जातः, तस्य सूचना प्रायः तस्य तथा अस्माभिः अध्ययनं नैव क्रियते इति एकः विषयः भवितुम् अर्हति। अन्यः अस्पृष्टः विषयः संस्कृतसाहित्ये कविगोष्ठीनां वर्णनम्। एतदपि अन्वेष्टव्यः विषयः वर्तते। अत्र महती संभावना वर्तते। आवैदिककालात् आधुनिककालं यावत् कविगोष्ठीनां कुत्र कुत्र संस्कृते वर्णनं विहितम् इति अध्ययनं करणीयं स्यात्। प्रायः शोधछात्राः परिश्रमं कर्तुं नैव वाञ्छन्ति। पकी पकाई सामग्री मिल जाए और उसको हम ले लें। तो राधा वल्लभ जी का कोई काव्य छपा हो तो हम उसको ले लें, क्योंकि उन पे आसानी से मिल जाएगा। इससे कुछ नहीं मिलेगा। आप परिश्रम कीजिए, ऐसे विषय लीजिए जिन पर कि किसी ने ध्यान नहीं दिया है। तो वैदिक ग्रंथेष्वपि कथम कवयः काव्यं प्रस्तुन्वन्ति, कथम काव्यपाठः क्रियते समाजे इति वर्णनं संहितासु प्राप्यते। तस्य अन्वेषणं करणीयं। कवीनां वर्णनं तु बहुशः प्राप्यते मंत्रेषु। कवि एंड काव्येन अथर्ववेद इति शेंडे महोदयानां महाराष्ट्रीय पंडितः वर्तते, विद्वान् वर्तते, तस्य ग्रन्थः वर्तते, तस्य अध्ययनं करणीयं। तथैव मयिन्कर महोदयेन ऋग्वेदिक फाउंडेशन्स ऑफ संस्कृत पोएटिक्स इति ग्रन्थः तेन प्रणीतः। ऋग्वेदे काव्यशास्त्रस्य कथं विचाराः प्रकटिताः, कवि विषये कविमधिकृत्य ऋग्वेदे किं किं प्रोक्तम् इति सर्वं संकलनं तेन कृतं। तो तत्र कवयः कथं पाठं कुर्वन्ति इति वर्णनं विहितं। तो काव्यपाठस्य कविसम्मेलनेषु, कविगोष्ठीषु, कविसमवायेषु काव्यपाठस्य परम्परा आवेदिककालाद्या प्रचलति। कथं सा कालिदासस्य काले अन्येषां कवीनां यथा भर्तृहरि यथा हयग्रीववध महाकाव्यं तत्र प्रवरसेनस्य नृपतेः पुरः तेन भर्तृमेण्ठेन प्रस्तुतं। राज्यसभायां गोष्ठी भवति, तत्र भर्तृमेण्ठः स्वकीयं महाकाव्यं तत्र समग्रं प्रस्तौति। अनन्तरं च कथं प्रशंसा जायते। समग्रमपि महाकाव्यं तेन पठितं, पाठः कृतः। ये जनाः सभासदाः सन्ति ते तूष्णीं भूत्वा शृण्वन्ति। राजापि किमपि न कथयति। अयं भर्तृमेण्ठः चकितः सञ्जातः, यत् कोऽपि प्रशंसां नैव करोति। अनन्तरं राजा तत्र सेवकम् आदिशत् यत् स्वर्णमयी काचन स्थालिका, किमपि पात्रम् आदेयम् आनयन्तु। तो स्वर्णमयी कापि स्थालिका तेन थाली तेन आकारिता। तो अनन्तरं च भर्तृमेण्ठम् असौ अकथयत् यत् स्वकीया या कृतिर्वर्तते, पाण्डुलिपिर्या वर्तते, सा अस्मिन् पात्रे स्थापनीया। यतोहि एतावान् रसः अस्मिन् भवतां काव्ये स्रवते यत् क्वचित् तस्य रसस्य श्रवणं न जायेत इति कृत्वा स्वर्णपात्रे एतत् स्थापनीयम् इति तेन प्रशंसा तथा कृता। कर्मणैव प्रशंसा तेन कृता। तो कविगोष्ठेरनन्तरं एतादृशी प्रशंसा राजा करोति इति कथा, पारंपरिकी कथा तत्र प्राचीन ग्रंथेषु चर्चिता वर्तते। हयग्रीववध महाकाव्यं तु प्रसिद्धं। काव्यप्रकाशे उद्धरणानि प्राप्यन्ते। राजशेखरस्य काव्यमीमांसायाम् उद्धरणानि प्राप्यन्ते। अन्येषु ग्रन्थेषु अपि उद्धरणानि प्राप्यन्ते।
तस्य चर्चा कल्हणेन राजतरङ्गिण्यामपि कृता। इयं कथा राजतरङ्गिण्यां मे वर्णिता वर्तते। अतएव कथं काव्यपाठः क्रियते, कथं जनाः तूष्णीं भूत्वा शृण्वन्ति। यदि एतादृशं गहनं गम्भीरं रसमयं काव्यं वर्तते, यद् मध्ये मध्ये वाह वाह साधु साधु इति किमपि कथयामः तर्हि कवेः तत्र बाधा भविष्यति काव्यपाठे। अतएव सर्वे मुग्धाः भूत्वा शृण्वन्ति, केवलम् अन्ते एव प्रशंसां तथा ते प्रकटीकुर्वन्ति इति एतादृशीभिः कथाभिः अस्माभिः ज्ञातुं शक्यते। तत्र राजशेखरेण काव्यमीमांसायां काव्यपाठः कविभिः कथं करणीयम् इति एकस्मिन् अध्याये वर्णनमेव कृतं। पठितुं वेत्ति यः स परं तस्य सिद्धा सरस्वती। कविभिः काव्यानि प्रणीयन्ते, किन्तु वस्तुतः कविः असौ स एव भवति। सरस्वती तु तस्मै प्रसीदति यः काव्यपाठं कर्तुं जानाति। यदि पाठं न जानाति तर्हि काव्यरचनया को लाभः? तो पाठस्य प्रशिक्षणं करणीयं। कविगोष्ठीषु पाठः कथं करणीयः कवितायाः काव्यस्य वा इति तत्र अभ्यासः करणीयः इति एतादृशी परंपरा वर्तते। मंखस्य महाकाव्यं वर्तते श्रीकंठचरितं। तत्र पंचविंशतमे अन्तिमे सर्गे कविगोष्ठी वर्णिता। ऐतिहासिकी कविगोष्ठी तत्र वर्णिता। प्रायशः 50 कवयः तत्र सम्मिलिता। तेषां नामानि दत्तानि। तानि प्रसिद्धानि सन्ति। केचन जनाः तत्र प्रसिद्धाः सन्ति। तेषु ज्ञाताः भवन्ति। राजतरङ्गिण्याः अपि ज्ञाताः भवन्ति। तत्र मम्मटः वर्तते, अन्येपि तत्र श्रीहर्ष नृपतिः वर्तते, अन्येपि जनाः तत्र सन्ति। तत्र स्वकीयं काव्यं ते पठन्ति। अस्य श्रीकण्ठचरितस्यापि पाठः तस्यां कविगोष्ठ्यां सञ्जातः इति असौ वर्णयति। तत्र कविगोष्ठ्यां किं किं भवति? यतोहि कश्मीरे इयं गोष्ठी भवति। इदानीं तु श्रीनगर इति कथ्यते, तदानीं तु प्रवरपुरम् इति कथ्यते स्म। तस्मिन् प्रवरपुरे अमात्यस्य कस्यचित् राजप्रासादे इयं कविगोष्ठी सञ्जाता। कथं हसन्ती स्थाप्यते, प्रतिकवेः सम्मुखं हसन्ती अङ्गीठी स्थाप्यते, यतोहि शीतं वर्तते इति वर्णनं तत्र विधीयते। तो कविगोष्ठीषु कथं जनाः उपविशन्ति, कथं प्रत्येकस्य वारं समायाति, कथं काव्यपाठं कुर्वन्ति इति 12 शतके श्रीकण्ठचरिते, 12 शतके विरचिते श्रीकण्ठचरिते मंखेन वर्णितम्। एतदपि महाकाव्यम् अत्यन्तमेव समृद्धम् उत्कृष्टं महाकाव्यं वर्तते। माघस्य अनन्तरं रत्नाकरः माघम् अतिशेते इति परंपरा कविप्रशस्तिषु गीयते। मास्तु सन्तु चत्वारः उददया इमे इति धात्रा पंचमः रत्नाकरः सृष्टा इति एकस्मिन् श्लोके कथ्यते। और यमक प्रयोगे श्लेषे च रत्नाकरः माघम् अतिशेते इत्यपि एकस्यां कवि प्रशस्तौ कथ्यते। हरविजय महाकाव्यं रत्नाकरस्य वर्तते। मंखस्य श्रीकंठचरितं वर्तते। कफिणाभ्युदय महाकाव्यं वर्तते। अत्र कफिणाभ्युदयस्यापि उद्धरणानि काव्यप्रकाशे प्राप्यन्ते। प्रसिद्धं महाकाव्यं वर्तते। बहूनि महाकाव्यानि माघ भारवी माघयोरनन्तरं तत्र अस्माभिः प्राप्यन्ते। एतेषु महाकाव्येषु काव्यपाठान् अधिकृत्यापि उल्लेखाः यदि प्राप्यन्ते तर्हि तेषां संकलनं विधाय कविगोष्ठ्यः कथं विधीयन्ते स्म। 18 शतके, 19तमे शतके, 20तमे शतके कविगोष्ठ्यः कथं समायोज्यन्ते स्म इति अस्माभिः अनुसन्धानं कर्तुं शक्यते। यदि प्राचीनकालम् आश्रित्य अनुसन्धानं न क्रियते तर्हि आधुनिककाले कविगोष्ठीनां, संस्कृतकविगोष्ठीनां सञ्चालनं, समायोजनं, के कवयः तत्र काव्यपाठम् अकुर्वन्त इदानीं कुर्वन्ति इति अस्माभिः अनुसन्धानं कर्तुं शक्यते। अयम् एकः विषयः भवितुमर्हति अनुसन्धानस्य, यत् प्राचीनकालात् आधुनिककालाच्च कविगोष्ठीनां समायोजनं संस्कृते। तत्र कालविभाजनं कर्तुं शक्यते। वैदिककाले, मध्यकाले, कालिदासस्य काले वा, अथवा 10-11 शतकयोर्वा, अथवा आधुनिके काले वा इति विभाजनं कृत्वापि अनुसन्धानं कर्तुं शक्यते। अन्यः यः विषयः भवितुमर्हति सः कविप्रशस्तयः।
संस्कृतसाहित्ये कविप्रशस्तयः यद्यपि कैश्चित् विपश्चिद्भिः विद्वद्भिः कविप्रशस्तीनां सङ्कलनं कृतं, किन्तु अत्र बहु कार्यं कर्तुं शक्यते। व्यासप्रशस्तयः वाल्मीकिप्रशस्तयः इति पुस्तकद्वयं वि राघवन् महोदयेन सम्पादितं। तेन व्यासप्रशस्तयः याः उपलभ्यन्ते तासां सङ्कलनं कृतम्। आदिकवेः वाल्मीकेः याः प्रशस्तयः उपलभ्यन्ते तासामपि सङ्कलनं तेन कृतम्। कालिदासस्य सर्वाः प्रशस्तयः क्वचित् नैव सङ्कलिताः, मया न दृष्टः। यदि कस्मिंश्चित् ग्रन्थे केनचित् विदुषा कालिदासस्य सर्वाः प्रशस्तयः सङ्कलिताः स्युः तर्हि अहं नैव जानामि, किन्तु एतत् कार्यं कर्तुं शक्यते। यतोहि कालिदासस्य 100 प्रायः प्रशस्तयः स्युः। प्रत्येकं प्रशस्तौ किञ्चित् नवीनं तत्र कथयति कविः। उपमा कालिदासस्य इति तु कथितम्। अस्पृष्टदोषा नलिनीवरिष्ठा मुक्तावलीव ग्रथिता गुणौघैः न कालिदासादपरस्य वाणी, प्रियाङ्कपालीव विमर्दरद्या न कालिदासादपरस्य वाणी इति समग्र काचन समीक्षा अत्यन्तमेव सहृदयतया कालिदाससाहित्यस्य सम्पूर्णसाहित्यस्य एकस्मिन्नेव श्लोके तेन कृता। उपमापि तेन प्रदत्ता तत्र प्रियाङ्कपालीव विमर्दरद्या इति प्रत्येकं शब्दः अत्यन्तमेव व्यञ्जकः वर्तते। कालिदासस्य काव्यम् इव कालिदासस्य प्रशस्तिः अत्यन्तमेव व्यञ्जना गर्भिता वर्तते। यथा प्रियाङ्कपाली विमर्दरद्या भवति तथैव कालिदासस्य कविता विमर्दरद्या वर्तते। यथा यथा विमर्दः क्रियते, यथा यथा अवगाहनं क्रियते, तथा तथा स्वकीयां रमणीयतां नित्यं नवीनतया प्रकटीकरोति। यथा यथा सुरतकाले रमण्याः विमर्दः क्रियते तथा तथा आनन्दः समृद्धिं याति, तथा तथा कालिदासस्य कविताया यथा यथा अवगाहनं क्रियते तथा तथा रमणीयतां स्वकीयां सा प्रकटीकुरुते इति असौ कविप्रशस्तिकारः कथयति। एवं कविप्रशस्तयः कालिदासमधिकृत्य 100 प्रायः स्युः। माघमधिकृत्य बह्व्यः सन्ति, भारवीमधिकृत्य सन्ति। संस्कृतकवीनां विषये याः कविप्रशस्तयः यत्र कुत्रापि भवेयुः तासां सर्वासाम् अन्वेषणं तेन किं भवति, तेन संस्कृतसाहित्यस्य एका छविः अस्माभिः आविष्कर्तुं शक्यते। यत् संस्कृतसाहित्यस्य एतादृशः इतिहासः कविप्रशस्तिभिः अस्माभिः ज्ञातुं शक्यते। यथा राजशेखरेण 37 कवीनां प्रशस्तयः प्रणीताः। ताश्च प्रशस्तयः जल्लणस्य सूक्तिमुक्तावल्याम् उदाहरताः। राजशेखरेण पाणिनेः कालिदासात् विकटनितम्बां सुभद्रां शीलाभट्टारिकां यावत् ये कवयः यायाश्च कवयः दशमशतकं यावत् सुज्ञाता सुविदिता आसन् तासां प्रशस्तयः 37 श्लोकेषु गुम्फिताः। तेन 37 कवीनां काचन सुदीर्घा परंपरा अस्माकं पुरतः समुन्मीलति। तेन संस्कृतसाहित्यस्य कश्चन इतिहासः अस्माभिः आविष्कर्तुं शक्यते। तेषु बहवः कवयः इदानीम् अस्माभिः नैव ज्ञायन्ते। सा सूची अस्माभिः द्रष्टुं शक्यते। मम पुरतः वर्तते। तत्र दिवाकर, श्रीहर्ष, त्रिलोचना, गणपति, प्रद्युम्नः, मयूरस्तु ज्ञायते, बाणोऽपि ज्ञायते, किन्तु भर्वुः इति तत्र उल्लिखितः। भर्वुस्तु बाणभट्टस्य गुरुः आसीत्, किन्तु तस्य ग्रन्थः काव्यग्रन्थः न प्राप्यते। दिवाकरस्यापि काव्यग्रन्थः न प्राप्यते। गणपतिः तत्र उल्लिखितः। बहवः कवयः तत्र उल्लिखिताः सन्ति, इदानीं ते नैव ज्ञायन्ते। किन्तु राजशेखरस्य पुरतः काचन कविपरम्परा आसीत्। एतेषां कवीनां प्रशस्तिमसौ गुम्फति। मायुराजस्य प्रशस्तिः अत्यन्तमेव रमणीया वर्तते। मायुराजसमोजज्ञे नान्यः कलचुरिः कविः। 5 नाटकानि रूपकाणि मायुराजेन प्रणीतानि। अत्यन्तमेव महान् नाट्यकारः अयम् आसीत्। भीमटः अत्यन्तमेव प्रख्यातः नाट्यकारः राजशेखरस्य काले आसीत्। तस्य प्रशस्तिः अत्र वर्तते। एताभिः प्रशस्तिभिः ये कवयः इदानीं नैव ज्ञायन्ते तेषां महिमा अस्माभिः ज्ञातुं शक्यते। 37 प्रशस्तयः राजशेखरस्य सन्ति। बाणभट्टस्य हर्षचरिते केषाञ्चित् कवीनां प्रशस्तयः सन्ति। धनपालस्य तिलकमञ्जर्यां केषाञ्चित् कवीनां प्रशस्तयः सन्ति। तत्र गङ्गादेव्याः महाकाव्ये कवीनां प्रशस्तयः सन्ति। मधुरा विजय महाकाव्यं वर्तते। रामभद्राम्बायाः महाकाव्यं वर्तते रघुनाथविजयं। तत्र कविप्रशस्तयः सन्ति। एतादृशैः महाकाव्यैः
कविपरम्परा अपि ज्ञायते यत् प्रत्येकं महाकाव्ये कविपरम्परा कीर्तिता। कालिदासेन तथा परिगणनं नैव कृतं। रघुवंशे पूर्वसूर्यः आसन् इति केवलं सामान्या संज्ञा तेन प्रणीता। पूर्वसूरिभिः कृते वाग्द्वारे अहं सञ्चरिष्यामि इति असौ, अथवा कृतवाग्द्वारे वंशेऽस्मिन् पूर्वसूरिभिः इति श्लोके कथयति। किन्तु ये परिवर्तिनः कवयः सन्ति ते तु कवीनां परिगणनं कुर्वन्ति। अस्माकं पूर्वसूर्याः एते सन्ति, तेषां प्रशस्तिरपि ते रचयन्ति। बाणभट्टः स्यात्, धनपालः स्यात्, गंगादेवी स्यात्, तिरुमलाम्बा स्यात्। एतैः कविभिः याः कविप्रशस्तयः स्वकीयेषु काव्येषु प्रणीताः सन्ति, तासां सङ्कलनं यदि क्रियते तर्हि महान् साहित्यभाण्डागारः संस्कृतस्य पुनरुद्धृतः स्यात्। एतत् कार्यं नवीनं कर्तुं शक्यते। कश्चन यदि कर्तुं शक्नोति तर्हि कुर्यात् इति। अन्यः यः विषयः भवितुमर्हति सः महिलाकवीनां विषये अन्वेषणं करणीयम्। महती उपेक्षा जाता, विडम्बना वर्तते। गंगादेव्याः महाकाव्यं मधुरा विजय महाकाव्यम् अत्यन्तमेव भव्यं रमणीयम् उदात्तं महाकाव्यं वर्तते। कालिदासस्य तुलनाम् अर्हति इयं गंगादेवी। तादृशी तस्याः कविता वर्तते, किन्तु स्त्री वर्तते अतः उपेक्ष्यते। तस्याः ये अस्माभिः उपेक्ष्यते। ये संस्कृतसाहित्यलेखकाः सन्ति ते गंगादेवीं, तिरुमलाम्बां, एतादृशीनां महिलाकवीनां चर्चां नैव कुर्वन्ति। मया ग्रन्थः इदानीं प्रणीयते, सद्यः प्रकाशमेष्यति। तत्र रघुनाथ विजय महाकाव्यं तिरुमलाम्बायाः वर्तते। गंगादेव्याः यद् महाकाव्यं वर्तते मधुरा विजय महाकाव्यं, तिरुमलाम्बायास्तु चंपू काव्यं वर्तते। अस्याः रामभद्राम्बायाः रघुनाथ विजय महाकाव्यं वर्तते। अत्यन्तमेव श्रेष्ठानि महाकाव्यानि एतानि सन्ति। विज्जिका तो सा कालिदास तुलनाम् अर्हति इति राजशेखरः स्वयमेव कथयति। बाणभट्टस्य तुलनाम् अर्हति शीलाभट्टारिका इति राजशेखरः स्वयमेव कथयति। शीलाभट्टारिका वाची बाणस्योक्तिषु सा यदि पाञ्चाल्याः रीते यदि प्रकर्षः क्वचित् अवलोकितुं शक्यते तर्हि शीलाभट्टारिकायाः कवितायां वा स्यात्, बाणभट्टस्य कवितायां वा स्यात् इति राजशेखरः कथयति। विज्जिकायाः प्रशंसाम् असौ राजशेखरः कविप्रशस्तिं करोति। सापि कालिदासवत् तुल्या वर्तते इति एते आचार्याः कथयन्ति। किन्तु अस्माभिः इदानीम् एतासां महिला प्रायशः 100 प्रायाः महिलाः सन्ति। वैदिकाः ब्रह्मवादिन्योऽपि सन्ति। यही अद्भुतं कार्यं कृतं। तासां सूचना ताः अधिकृत्य अस्माभिः कार्यं नैव विधीयते। मम व्याख्यानानि सन्ति, तानि श्रोतुं शक्यन्ते। मम पुस्तकं क्वचित् आगच्छेत्, तस्य अध्ययनं कर्तुं शक्यते। किन्तु तत्र महती अन्यापि संभावना वर्तते यत् अन्याः याः महिलाः सन्ति, याः विस्मृताः सन्ति, तासां रचनाः अन्विष्य अस्माभिः प्रकाशनीयाः। अन्यः यः विषयः वर्तते यत् संस्कृते मुस्लिम मतावलम्बिनां साहित्यं, क्रिश्चियन मतावलम्बिनां साहित्यं समयः अधिकः सञ्जातः। अत्र कार्यं बहु अवशिष्टं वर्तते। इदानीमेव तत्र यीशु महाकाव्यं तस्य कस्यचित् यूरोपियनस्य पण्डितस्य प्रणीतं केनचित् बङ्गीय युवपण्डितेन प्रकाशितम्। इदानीं मम टेबल उपरि आसीत्। इदानीं तु तत्र मया तद्विषये किञ्चित् वक्तव्यं प्रदत्तं वर्तते। क्रिस्तुचरितं वर्तते, अन्यच्च प्रचुरं साहित्यं वर्तते। क्रिस्तुभागवतं वर्तते देवस्या महोदयस्य। सम्पूर्णमपि क्रिस्तोः चरितं तेन महाकाव्यत्वेन उपनिबद्धं। महाकाव्यं रमणीयं वर्तते। असौ पण्डितः वर्तते केरलदेशीयः। तो बहवः ग्रन्थाः सन्ति क्रिश्चियन मतावलम्बिनां संस्कृते, तेषां साहित्यं वर्तते। मोहम्मदीयानां बहवः ग्रन्थाः सन्ति। अक्बरस्य शासनकाले अभूतपूर्वा समुन्नतिः संस्कृतस्य सञ्जाता। अत्यन्तमेव अभूतपूर्वा समुन्नतिः सञ्जाता। एतदहं साधिकारं वदामि, यतोहि मया अध्ययनं कृतं यत् अक्बरेण किं किं कृतं, कथं तेन योगवासिष्ठस्य फारसीभाषायाम् अनुवादः कृतः, कथं तेन महाभारतस्य रज्मनामा इति महान् प्रयासः तस्य वर्तते। संस्कृतमूलश्लोकाः सन्ति प्रामाणिकसंस्करणात् पाण्डुलिपिभ्यः, अनन्तरं च पार्सीकभाषानुवादः, अनन्तरं च अत्यन्तमेव रमणीयं चित्रं। तेन एतादृशं पुस्तकं नाना प्रत्ययः निर्माय वितीर्णं
स स्वकीयान् सामन्तान् स्वकीय राजसभायाः जनान् असौ कथयति यत् एतत् महाभारतम् अध्येतव्यम्। अथर्ववेदस्य अनुवादः तेन कारितः। तो महान महती संभावना अकबरस्य शासनकाले शाहजहां शाहजहां इत्यस्य शासनकाले जहांगीरस्य शासनकाले वा संस्कृते प्रादुरभूवन्। पार्सिककोशाः निर्मिताः, संस्कृते नवीना शैली समागता, पार्सिक भाषायाः सम्पर्केण संस्कृते किञ्चित् नवीनः वायुः प्रावहत्। तद्विषये अन्वेषणं कर्तुं शक्यते, कथं शैली परिवर्तते, कथं बिहारी कवयः काव्येषु दोहा काव्येषु नवीना शैली उज्जृम्भते, पंडितराज जगन्नाथस्य श्लोकेषु मुक्तकेषु सा नवीनता क्वचित् आयाति। तस्य अन्वेषणम् अस्माभिः करणीयं, यतोहि शाहजहां सम्राजः शाहजहां बादशाहस्य सभायां पंडितराज जगन्नाथः वर्तते। महान् तस्य गर्वः वर्तते यत् दिल्लीश्वरः असौ वर्तते, तस्य राजसभायाम् अहम् अस्मि। तादृशः समादरः तेन शाहजहां सम्राजः राजसभायां प्राप्तः, समादरोऽपि प्राप्तः। महान् दार्शनिकः कवीन्द्राचार्य सरस्वती स शाहजहां सम्राजः राजसभायां गतवान्। तस्य उपदेशेन शाहजहां तत्र यः धर्मकरः आसीत्, जजिया करः यः आसीत् शुल्कं, तस्य मोचनं कृतवान्। जजिया उन्होंने हटा दिया कवीन्द्राचार्य सरस्वती के कहने से शाहजहां ने बहुत प्रभावित हुए। तेते सम्राजः कथं वैदिकैः दार्शनिकैः वेदांत चिन्तकैः चर्चां कुर्वन्ति, कथं सम्पर्कः भवति एतेषाम् इति, तेन साहित्ये नवीनाः विचाराः प्रादुर्भवन्ति इति महती अन्वेषणस्य संभावना अत्र वर्तते। एतस्य विषये बहु वक्तुं शक्यते। प्रचुरा सामग्री वर्तते, अपारा सामग्री वर्तते, यतोहि उपेक्षा अस्माभिः क्रियते। एतत् हेया वर्तते एतत् सर्वम् इति कृत्वा अस्माभिः उपेक्षते, एतत्तु अस्माकमेव हीनता वर्तते, किं कथ्येत। एतदेव उक्त्वा अहं विरमामि।